జై శ్రీకృష్ణ జై గోవింద శ్రీమన్నారాయణంలోని 63వ దశకం గోవర్ధనోద్ధరణము. దదృశిరే కిల తక్షణమక్షతస్తనితజృంభితకంపితదిక్తటాః శుషమయా భవదంగతులాం గతాః వ్రజపదోపరివారిధరాస్త్వయా విపులకరకమిశ్రైః तोयधारानिपातैः दिशि दिशि पशुपानां मण्डले दण्ड्यमाने कुपितहरिकृतान्नः पाहि पाहीति तेषां वचनमजितशृण्वन् मा बिभीतेत्यभाणीः कुल इह खलु गोत्रो दैवतं गोत्रशत्रोः विहतिमिह सरुन्ध्यात् को नु वंशस्य योऽस्मिन् इति सहिसितवादी देवगोवर्धनाद्रिं त्वरितमुदमुमूलो मूलतो बालदोर्भ्यां तदनु गिरिवरस्य प्रोद्धृतस्यास्य तावत् सिकतिलमृदुदेशे दूरतो वारितापे परिकरपरिमिश्रान् धेनुगोपानधस्तात् उपनिदधदधत्ताः हस्तपद्मेन शैलम् भवति विधृतशैले बालिकाभिर्वयस्यैः अपि विहितविलासं केलिलापादिलोले सविधमिलितधेनुरेकहस्तेन कण्डूयति सति पशुपालास्तोषमैषन्त सर्वे अतिमहन् गिरिरेष तु वामके करसरोरुहितं धरते चिरं किमिदमद्भुतमद्रिबलं द्विति त्वदवलोकिभिराकधिगोपकैः अहह धार्ष्ट्यममुष्यवटोद्गिरं व्यथितबाहुरसावरोपयेत् इति हरिस्त्वयि बद्धविगर्हणो दिवससप्तकमुग्रमवर्षयत् अचलति त्वयि देवपदात्पदं गलितसर्वजले च घनोत्करे अपहृते मरुतां पतिः त्वदभिशङ्कितधिः समुपाद्रवत् शममुपेयुषि वर्षभरे तदा पशुपधेनुकुले च विनिर्गते भुवि विभो समुपाहितभूतरः प्रमुदितैः पशुपैः परिरेभिषे धरणिमेव पुरा धृतवानसि क्षितिधरो धरणे तव खश्रमः इति नुतस्त्रिदशैः कमलापते गुरुपुरालय पालय मां गदात्. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. జై శ్రీకృష్ణ జై గోవింద శ్రీమన్నారాయణంలోని గోవర్ధనోద్ధరణము అను 63వ దశకం సమాప్తం. జై గోవింద జై శ్రీకృష్ణ. ఓం నమో నారాయణ.